मुक्ताविद्रुमहेमनीलदवल छायैर्मुकैः श्रीक्षणैः युक्ताम् इन्दुनिबद्धरत्नमकुटाम् तत्त्वार्धवर्णात्मिकाम् गायत्रीं वरदाभयां कुशकशा शुभ्रं कपालं गदां शङ्खं चक्रमदारविन्दयुगलं हस्तैः वहन्तीं भजे मुक्ताविद्रुमहेमनीलदवल छायैर्मुकैः श्रीक्षणैः युक्ताम् इन्दुनिबद्धरत्नमकुटाम् तत्त्वार्धवर्णात्मिकाम् गायत्रीं वरदाभयां कुशकशा शुभ्रं कपालं गदां शङ्खं चक्रमदारविन्दयुगलं हस्तैः वहन्तीं भजे मुक्ताविद्रुमहेमनीलदवल छायैर्मुकैः श्रीक्षणैः युक्ताम् इन्दुनिबद्धरत्नमकुटाम् तत्त्वार्धवर्णात्मिकाम् गायत्रीं वरदाभयां कुशकशा शुभ्रं कपालं गदां शङ्खं चक्रमदारविन्दयुगलम् हस्तैः वहन्तीं भजे మీకు గనక ఈ వీడియో నచ్చితే ఒక లైక్ కొట్టండి ఇంకా మేము చేసే వీడియోలు మీకు డైరెక్ట్గా రావాలంటే మా ఛానల్ను సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ తప్పకుండా క్లిక్ చేయండి